नमस्कारः शुभसन्ध्या मित्राणि। अद्य वयं संस्कृतव्याकरणभागस्य प्रत्ययसन्दर्भे चर्चां कुर्मः। प्रत्ययः कश्चन अत्यन्तमहत्त्वपूर्णः अंशः भवति संस्कृतव्याकरणक्षेत्रे। अतः वयम् अद्य संस्कृतप्रत्ययसन्दर्भे चर्चां कुर्मः, यत्र वयं कृदन्तप्रत्यय पुनश्च तद्धितप्रत्ययानां विषये किञ्चित् मुख्यरूपेण चर्चां कुर्मः, पुनश्च केचन महत्त्वपूर्णप्रश्नानाम् अपि अत्र व्याख्यानमपि कुर्मः। आरम्भं कुर्मः अद्यतनसत्रम्। इदानीं पर्यन्तं यदि भवन्तः अस्माकं चैनल् सब्स्क्रैब् न कृतवन्तः सब्स्क्रैब् कुर्वन्तु, येन भवन्तः कक्षायाः सूचनां प्राप्स्यन्ति। पुनश्च प्रतिदिनं यत् अस्माकं क्विज् भवति तदपि भवन्तः इतः सूचनामपि प्राप्स्यन्ति। भवन्तः फेस्बुक् मध्ये अपि माम् अन्वेषणं कर्तुम् अर्हन्ति। फेस्बुक्तः अपि भवन्तः नूतन अपडेट् अपि भवन्तः प्राप्स्यन्ति। टेलिग्राम् मध्ये यदि भवन्तः प्रविशन्ति ततः PDF नोट्स् आदिकमपि प्राप्स्यन्ति। पूर्वदिवसे एव अहम् उक्तवान् प्रत्यय इत्युक्ते किं, पुनश्च प्रत्यय कतिविध एतेषु विषयेषु चर्चा अस्माकं जाता। तथापि एकवारं सामान्यरूपेण सिंहावलोकनं कुर्मः। धातोः प्रातिपादिकाच्च परं यः युज्यते सः प्रत्ययः कथ्यते। अर्थात् धातुः पुनश्च प्रातिपादिकात् परं। धातुः भवतु तथा प्रातिपादिकः अर्थात् शब्दस्य मूलं भवति प्रातिपादिकम्। उभयोः परं यः युज्यते, यस्य योजनं भवति सः प्रत्ययः इति कथ्यते। मुख्यतः प्रत्ययाः पञ्चविधाः सन्ति, किन्तु अत्र त्रिषु विधिषु एव त्रिषु भागेषु एव अत्र विभक्ताः सन्ति। अत्र तेषां विषये चर्चां कुर्मः। धातोः परं भवति कृदन्तप्रत्ययाः, ये भवन्ति ता, तबतु, शत्रु, शानस्, एते सर्वे भवन्ति कृदन्तप्रत्ययाः। तथैव तद्धितप्रत्ययाः इत्युक्ते लूप्, मतूप्, यण्यत्, एते सर्वे भवन्ति तद्धितप्रत्ययाः। तथैव अग्रे स्त्रीप्रत्ययः विषये चिन्तनं कुर्मः चेत् टाप्, गीप्, टाप्, गीप्, गीस्, एते सर्वे स्त्रीप्रत्ययस्य अंशाः भवन्ति। एवं प्रकारेण अस्माकं दैनन्दिनव्यवहारव्याकरणे प्रायतः कृदन्त तद्धित पुनश्च स्त्रीप्रत्ययस्य अधिकप्रयोगः भवति। अतः तान् आधृत्य एव वयम् अद्य चर्चां कुर्मः। इतोपि किञ्चित् पश्यामः। कित् प्रत्ययान्त केचन भवन्ति, यथा तबतु प्रत्ययः, एतेषां कः लोपः भवति। तबतु प्रत्ययः, ता प्रत्ययः, तीन् प्रत्ययः, क्यप् प्रत्ययः, एतेषां किं भवति, क इत्यस्य वर्णस्य लोपः भवति। यदापि एते प्रत्ययाः धातोः साकं भवतु अथवा प्रातिपादिकेन सह भवति, यदापि योजनं भवति तदा सर्वेषाम् एतेषां क वर्णस्य लोपः भवति। केवलं यथा तबतु अस्ति तबत् इति प्रत्ययस्य प्रयोगः भवति, त अस्ति केवलं त वर्णस्य एव प्रयोगः भवति, तीन् अस्ति केवलं क वर्णस्य लोपः भवति, केवलं ति इति वर्णस्य एव प्रयोगः भवति। इतोपि सामान्यरूपेण एकं भागं पश्यामः। यत् पुनश्च ण्यत् प्रत्ययः। यत् ण्यत् प्रत्ययस्य अन्तिमे आगच्छति यकारः एव आगच्छति, ल्य प्रत्ययस्य यकारः एव आगच्छति। यत् प्रत्ययस्य प्रयोगः कुत्र भवति, प्रारम्भिकसमये पश्यन्तु, यदि स्वरान्तः अस्ति तर्हि तत्र यत् प्रत्ययस्य प्रयोगः भवति। तथा व्यञ्जने यदि व्यञ्जनवर्णः यदि अन्ते अस्ति तर्हि तत्र किं भवति, ण्यत् प्रत्ययस्य प्रयोगः भवति। एतत् सर्वं किञ्चित् भवन्तः ध्यानेन अवगच्छन्तु, पश्यन्तु, स्क्रीन्शाट् अपि स्वीकुर्वन्तु, यतोहि एतेषां प्रयोगः एव अग्रे भविष्यति एव। पुनश्च यदा कदापि प्रत्ययस्य प्रयोगः भवति तदा किं भवति, गुण अथवा वृद्धिः अपि वर्णानां भवति। इदानीं प्रश्नोत्तराणां विषये सामान्यचर्चां कुर्मः। प्रथमप्रश्नः अस्ति विद्वान्। विद्वान् इत्यत्र कः प्रत्ययः। चत्वारः विकल्पाः सन्ति, शानच्, शत्रु, मतुप्, तुमुन्, एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु एव। विद्वान् कः प्रत्ययः इति। अतः सम्यक् उत्तरं भवति शत्रुप्रत्ययः इति। शत्रुप्रत्ययस्य अन्ते आगच्छति अत्। अत्र धातुः अस्ति विद् धातु, अत्र भवति विद्। इदानीम् एतयोः प्रयोगं कुर्मः। क्षणमेकं। विद् सूत्रं भवति विद्वस् इति सूत्रानुसारं किं भवति, ब इति वर्णस्य द इति वर्णेन सह युक्तो भूत्वा विद्व इति वर्णः शब्दः भवति। अनन्तरं पुनश्च शत्रुप्रत्ययः, शत्रुप्रत्ययस्य अत् आगच्छति, अतः सर्वे मिलित्वा भवति विद्वति इति। अनन्तरं शत्रुप्रत्ययस्य त्रिषु लिङ्गेषु भवति, यथा पुल्लिङ्गे विद्वान् भवति, स्त्रीलिङ्गे विद्वती भवति, अतः अत्र सम्यक् उत्तरं भवति विद्वान् इति। अग्रे गच्छामः अग्रिमं प्रश्नं प्रति।
घातकः शब्दे प्रकृतिप्रत्ययः कः अस्ति? घातकः इति एकः वर्णः अस्ति, तत्र पदः अस्ति, तत्र शब्दः वर्तते, तत्र प्रकृतिप्रत्ययः कः भवति? हन् प्लस् णुप् अथवा घत् प्लस् णुप् अथवा घत् प्लस् अक अथवा हन् प्लस् अक। वक्तुम् अर्हन्ति एव। सम्यक् उत्तरं किम् अस्ति? कामेण्ट् मध्ये अपि लिखितुम् अर्हन्ति। हाँ, अत्र अहं स्पष्टतां करोमि। अक् इति प्रत्ययः तु नास्ति एव, अतः तृतीय पुनश्च चतुर्थ प्रश्नः तु अशुद्धम् एव भवति। अग्रे पश्यन्तु, घत् प्लस् लुप्, घत् इति प्रत्ययः अपि नास्ति, एतदपि न वर्तते, अतः अत्र सम्यक् उत्तरं भवति हन्। हन् धातोः पुनश्च लुप् प्रत्ययस्य प्रयोगे घातक इति पदः सिद्धं भवति। लुप् प्रत्ययस्य अन्ते किम् आगच्छति? अक् इति आगच्छति। लुप् इति प्रत्ययस्य अन्ते आगच्छति अक् इति, अतः हन् प्लस् अक घातकः इति सिद्धं भवति। अग्रे गच्छामः। प्रणम्य इति शब्दे प्रकृतिप्रत्ययः कः अस्ति? प्रणम्य इति एकः शब्दः अस्ति, प्रणम्य शब्दे प्रकृतिप्रत्ययः कः भवति? प्रयुक्त णयुक्त ल्यप् अथवा प्रयुक्त नंयुक्त ल्यप्, प्रयुक्त नंयुक्त यत् अथवा प्रयुक्त नंयुक्त क्यप्। सामान्यरूपेण किञ्चित् अत्र स्पष्टताम् इतोपि करोमि। ये उत्तरं जानन्ति ते तु कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति एव, अत्र संशयः नास्ति। पश्यन्तु, प्रारम्भिकसमये अणम् इत्येव धातुः नास्ति, अतः प्रथमः तु अशुद्धं भवति। द्वितीय प्रयुक्त नंयुक्त ल्यप्, एतत् शुद्धं भवति। अग्रिमं द्वयं पश्यन्तु, यत् पुनश्च क्यप्। यत् प्रत्ययः कुत्र भवति? अहं पूर्वमेव उक्तवान्, यत् प्रत्ययस्य प्रयोगते स्वरान्ते, अर्थात् यत्र स्वरवर्ण अन्ते भवति तत्रैव यत् प्रत्ययः भवति, अतः एतदपि अशुद्धं भवति। अग्रे अस्ति क्यप् प्रत्ययः। क्यप् प्रत्ययानां विषये पूर्वमेव उक्तवान्, इत्यप्रत्ययः भवन्ति, यथा स्तुत्यः, शिष्यः, आदृत्यः, भृत्यः, एते केचन निर्दिष्टाः सन्ति एव क्यप् प्रत्ययार्थम्, अतः एतदपि न भवति। अत्र सम्यक् उत्तरं भवति प्रणम्य इति, प्रयुक्त नंयुक्त ल्यप् प्रणम्य इति। अग्रे पश्यामः। यथा सामान्यचर्चामपि करोमि एतस्मिन् विषये। ल्यप् प्रत्ययस्य अन्ते आगच्छति यकार, पुनश्च णत्वविधि अनुसारं रकारात् परं न अस्ति, अतः तस्य ण भवति, अतः सर्वे मिलित्वा प्रणम्य इति सिद्धं भवन्ति। अग्रिमः अस्ति प्रश्नः, चतुर्थप्रश्नः। द्विस् प्लस् ल्यूट् किं भवेत्? द्विस् प्लस् ल्यूट् किं भवेत्? चतुर्थप्रश्नः एव अस्ति। द्विस् प्लस् ल्यूट् किं भवेत्? द्वेषणं, द्विषणं, द्वेष्टि, द्विषष्टि। सम्यक् उत्तरं ये जानन्ति कामेण्ट् मध्ये वक्तुम् अर्हन्ति एव। ल्यूट् प्रत्ययः अस्ति, ल्यूट् प्रत्ययस्य अन्ते किम् आगच्छति? अन् इति आगच्छति। ल्यूट् प्रत्ययस्य अन्ते आगच्छति अन् इति, अतः तदनुगुणं किं भवति एकवारं वयं पश्यामः। अन् इति अस्ति अन्तिमवर्णः, अतः द्विषष्टि न भवति, द्वेष्टि अपि न भवति। अत्र किञ्चित् द्रष्टव्यम् अस्माकं, द्वेषणं भवति अथवा द्विषणं भवति। सम्यक् उत्तरं ये जानन्ति ते तु कामेण्ट् बाक्स् मध्ये लिखन्ति एव। अत्र सम्यक् उत्तरं भवति द्विषणम् इति, अत्र सम्यक् उत्तरं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। पञ्चमः प्रश्नः अस्ति, घञ् प्रत्ययान्तपदं भवति। एतेषु कः घञ् प्रत्ययान्तपदः अस्ति? अर्थात् घञ् प्रत्ययान्तपदः कीदृशः भवन्ति? पुल्लिङ्गः भवन्ति, स्त्रीलिङ्गः भवति, नपुंसकलिङ्गः भवन्ति अथवा अव्ययं भवन्ति? अत्यन्तः सरलः प्रश्नः एव वर्तते। अत्र सम्यक् उत्तरं भवति, ये घञ् प्रत्ययान्तपदाः भवन्ति अथवा शब्दाः वर्तन्ते ते पुल्लिङ्गान्तशब्दाः भवन्ति सर्वदा। ते पुल्लिङ्गशब्दाः एव घञ् प्रत्ययान्तशब्दाः भवन्ति। तथा स्त्रीलिङ्गाः के भवन्ति? तीन् प्रत्ययशब्दः स्त्रीलिङ्गः भवति। नपुंसकपदं ल्यूट् प्रत्ययः भवति, किन्तु अव्ययपदं के भवन्ति? ल्यप् प्रत्ययः भवतु, तुमुन् प्रत्ययः भवतु, तव्य प्रत्ययः भवतु, एते सर्वे अव्यययुक्ताः भवन्ति। यदि भवन्तः विस्तृतरूपेण प्रत्ययसन्दर्भे पठितुम् इच्छन्ति, तत्सम्बन्धीय वीडियो एकं भिन्नरूपेण कुर्मः, तत्र एतेषु विषयेषु चर्चां कुर्मः एव। अत्र सम्यक् उत्तरं भवति पुल्लिङ्गान्त भवति घञ् प्रत्ययान्तशब्दः। अग्रिमप्रश्नः अस्ति, मुक्ता मोक्ता इत्यत्र कः प्रत्ययः अस्ति? ता प्रत्ययः, तृच् प्रत्ययः, ता प्रत्ययः, तवतु प्रत्ययः। सम्यक् उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु एव। मोक्ता इत्यत्र कः प्रत्ययः भवति? तबत् प्रत्ययः तु न भवति, यतोहि तबत् प्रत्ययस्य अन्ते आगच्छति तबत् इति। तथैव ता इति नाम्ना अपि प्रत्ययः अपि नास्ति, अतः एतदपि न भवति। बहुजनाः त इत्यपि वदन्ति, किन्तु अत्र त इति न भवति। अत्र शुद्धम् उत्तरं भवति तृच् प्रत्ययः। अत्र सम्यक् उत्तरं भवति तृच् प्रत्ययः इति। कथं भवति? अत्र मूलधातुः भवति मुच् इति,
अत्र मूलधातुः भवति मूच्। अनन्तरं त्रिच् प्रत्ययः च किम् आगच्छति? त आगच्छति। उभयोः मेलनं भूत्वा मुक्ता मोक्ता इति पदं सिद्धं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। मोदमानः इति, मोदमानः इत्यत्र कः प्रत्ययः अस्ति? मोदमानः इत्यत्र कः प्रत्ययः अस्ति? मूच् प्रत्यय इत्युक्ते मूच् धातु इत्युक्ते छोडना भवति, त्यागम् इति भवति, मूर्च्छति यद् भवति तदेव। मोदमानः इत्यत्र कः प्रत्ययः? मतु प्रत्ययः, शत्रु प्रत्ययः, सानच् प्रत्ययः, तवतु प्रत्ययः। सम्यक् उत्तरं ये जानन्ति ते तु वक्तुम् अर्हन्ति एव। पश्यन्तु, तवतु प्रत्ययः तु अत्र न भवति, यतोहि तवतु प्रत्ययस्य अन्ते तवत् इति आगच्छति, अतः अशुद्धं भवति। मतु तु एव कृदन्तप्रकरणे एव भवति, क्षम्यतां, मतु प्रत्ययस्य तद्धिते भवति, शब्दानाम् अनन्तरम् आगच्छति, यथा विद्वान् भवति। तथैव शत्रुप्रत्ययस्य अन्ते अत् इति आगच्छति, अतः एतदपि न भवति। अतः सम्यक् उत्तरम् अत्र भवति सानच् इति। सानच् प्रत्ययस्य अन्ते एव आन अथवा मान आगच्छति, अतः अत्र सम्यक् उत्तरं भवति सानच् प्रत्ययः इति। अग्रिमं प्रश्नं प्रति गच्छामः। ण्यत् प्रत्ययान्तं पदम् अस्ति। ण्यत् प्रत्ययान्तं कः पदम् अत्र वर्तते? देयं, श्रेयं, पुनश्च अस्ति कार्यं, पठितव्यं। सम्यक् उत्तरं ये जानन्ति वदन्तु, अधोभागे कमेण्ट् बाक्स् मध्ये वदन्तु एव सम्यक् उत्तरं किम् अस्ति। अत्र पश्यन्तु, पठितव्यम्, अत्र तव्य प्रत्ययः अस्ति अत्र, अतः एतत् न भवति एव। अतः प्रथमविकल्पत्रयमेव कदाचित् भवितुम् अर्हन्ति, अतः भवन्तः स्वयमपि एतद् वक्तुम् अर्हन्ति। एतस्य सम्यक् उत्तरं भवति कार्यम् इति। सम्यक् उत्तरम् अत्र भवति कार्यम्। इतोपि किञ्चित् अत्र वदामि। ण्यत् प्रत्ययः सर्वदा व्यञ्जनवर्ण यदि अन्ते अस्ति तत्रैव भवति। ण्यत् प्रत्ययस्य अन्ते अपि य आगच्छति। तथैव स्वरवर्णस्य अन्ते यद् अस्ति तत्र किं भवति? यत् प्रत्ययः भवति। अग्रे गच्छामः। स्तुत्यः। स्तुत्यः अत्र कः प्रत्ययः अस्ति? स्तुत्यः अत्र कः प्रत्ययः अस्ति? अन्यर्, क्यप्, यत्, ण्यत्। स्तुत्यः अत्र कः प्रत्ययः अस्ति? किञ्चित् अत्र पश्यामः। अन्यर् प्रत्ययः तु न भवति, यतोहि अन्यर् प्रत्ययस्य अन्ते अन्य इति आगच्छति। पुनश्च क्यप्, यत्, ण्यत् सर्वत्र यकारस्यैव लोपः भवति। इतोपि किञ्चित् यत् प्रत्ययः केषाम् अन्ते भवति? यदि स्वरवर्णः अस्ति चेत् तत्र भवति यत् प्रत्ययः। ण्यत् प्रत्ययः तथैव हलन्तवर्णानाम् अर्थात् व्यञ्जनवर्णे अन्ते अस्ति चेत् तत्रैव भवति। क्यप् प्रत्ययनिमित्तं केचन वर्णाः अत्र निश्चिताः सन्ति, केचन शब्दाः यथा इत्यः, स्तुत्यः, शिष्यः, आदृत्यः, भृत्यः, जुष्यः, एते सर्वे क्यप् प्रत्ययान्तशब्दाः भवन्ति। अतः अत्र शुद्धम् उत्तरं भवति क्यप् प्रत्ययस्य। स्तुति इत्यत्र कः प्रत्ययः इत्युक्ते क्यप् प्रत्ययः अत्र शुद्धमेव भवति। अग्रे गच्छामः। दशमप्रश्नः अस्ति। अवतारः इत्यत्र कः प्रत्ययः? घञ्, त, ल्यूट्, तव्यत्। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अवतार अत्र कः प्रत्ययः अस्ति? अवतार अत्र घञ् प्रत्ययः भवति, यतोहि त प्रत्ययस्य अन्ते तकार आगच्छति, ल्यूट् प्रत्ययस्य अन्ते अन इति आगच्छति, तथैव तव्यत् इति प्रत्ययस्य अन्ते तव्य आगच्छति। अतः अत्र सम्यक् उत्तरं भवति घञ् इति। कथं भवति? सामान्यरूपेण पश्यन्तु। अब उपसर्ग, पुनश्च तृधातु, घञ् प्रत्यय, घञ् प्रत्ययस्य अन्ते अस्ति अ इति। एवं प्रकारेण सिद्धं भवति। अग्रिमप्रश्नः अस्ति 11 प्रश्नः। लीखयुक्ततुमुं किं भवेत्? लिखितुं, लेखितुं, लिखितुं, लेखकः इति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। लेखकः अत्र घञ् प्रत्ययस्य प्रयोगः अस्ति। लिखितुं न भवति, अत्र सम्यक् उत्तरं भवति लेखितुम् इति। लिख् प्लस् तुमुन्, तुम् इति प्रत्ययस्य तुम् इति अन्ते अस्ति, तदेव अत्र प्रयोगं भवति। पुनश्च इकारस्य गुणं भूत्वा एव अत्र लिखितुम् इत्यस्य लेखितुम् एव सिद्धं भवति। अतः सम्यक् उत्तरम् अत्र अस्ति लेखितुम्। अग्रिमप्रश्नः अस्ति। शिक्षकः इत्यत्र प्रकृतिप्रत्ययः कः अस्ति? शिक्षक इत्यत्र प्रकृतिप्रत्ययः कः भवति? शिक्षायुक्त अकः अथवा क्षणमेकं, हाँ, शिक्षायुक्त अक, साहसयुक्त लुप्, शिक्षायुक्त लुप्, शिष्युक्त लुप्। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु एव। अत्र अक इति प्रत्ययः तु नास्ति एव, अतः एतत् अशुद्धं भवति। पुनश्च सास् इत्युक्ते शासनार्थं दर्शयति, अतः एतदपि न भवति।
अत्र सम्यक् उत्तरं सि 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 अत्र शिष्यः भवति, एतत् सम्यक् उत्तरं भवति शिक्षः इति। अतः सम्यक् उत्तरं भवति शिक्षः इति। शिक्षा प्लस् लु शिक्षकः इति सिद्धं भवति। अत्र लुब् इति प्रत्ययस्य अन्ते आगच्छति अक इति, अन्ते आगच्छति अकः, शिक्षयुक्त अक शिक्षकः इति सिद्धं भवति। अग्रे गच्छामः। तद्धितप्रत्ययस्य उदाहरणम् अस्ति, अर्थात् अधो ये विकल्पाः सन्ति तेषु कः तद्धितप्रत्ययस्य उदाहरणं वर्तते। गति, गतवान्, ददानः, श्रीमानः वक्तुमर्हन्ति एव। अत्र सम्यक् उत्तरं किं भवति? अत्र सम्यक् उत्तरं भवति चतुर्थविकल्पः श्रीमान् इति। तद्धितप्रत्ययान्तः भवति, यतोहि एतत् प्रातिपादिकम् अस्ति। प्रातिपादिकानां यदा आगच्छन्ति तदा तत्र किं भवति? तद्धितप्रत्ययानां प्रयोगः एव भवति। कृदन्तक्षेत्रे धातूनां परं कृदन्तस्य प्रयोगः भवति। गति अत्र पश्यन्तु, अत्र 3 प्रत्ययस्य प्रयोगः भवति। अत्र 3 प्रत्ययस्य एव गतिमध्ये प्रयोगः भवति, 3 इति प्रत्ययस्य। गतवान् अत्र तबतु प्रत्ययस्य प्रयोगः अभवत्। ददानः अत्र सानुस् प्रत्ययस्य प्रयोगः अभवत्। तथैव श्रीमान् इत्यत्र मतु प्रत्ययस्य प्रयोगः भवति। पूर्वमपि एतादृशस्य एकस्य उदाहरणमपि स्थापितवान्। प्रश्नमेकम्। इदानीं चतुर्दशप्रश्नः। संगतिः प्रकृतिप्रत्ययः कः अस्ति? पश्यन्तु, संयुक्त गतयुक्त 3 अथवा संयुक्त ति, संयुक्त गमयुक्त 3, संयुक्त गयुक्त 3। सम्यक् उत्तरं किं भवन्तः वक्तुम् अर्हन्ति एव। संयुक्त गमयुक्त 3, संयुक्त गमयुक्त 3 संगतिः एतत् सिद्धं भवति। गति इति तु अत्र न भवति, तथैव सम इति अपि धातुः नास्ति, गत् अपि नास्ति, सम अपि नास्ति, ग इति अपि नास्ति। अतः सम्यक् 3 एव भवति। पुनश्च ति इति अपि प्रत्ययः किमपि नास्ति। 3 इति प्रत्ययस्य ति एव अन्तिमम् एव भवति, ति इत्यस्य एव प्रयोगः भवति। अतः संगतिः अत्र संयुक्त गमयुक्त 3 संगतिः एव सिद्धं भवति। 3 प्रत्ययान्तशब्दः सर्वदा स्त्रीलिङ्गे एव प्रयोगः भवति। उपगम्यः इत्यत्र कः प्रत्ययः? उपगम्यः इत्यत्र कः प्रत्ययः? ल्यूट् अथवा यत्, ण्यत्, ल्यप्। सम्यक् उत्तरं भवन्तः अपि वक्तुम् अर्हन्ति। ल्यूट् प्रत्ययः न भविष्यति, यतोहि ल्यूट् प्रत्ययस्य अन्ते आगच्छति अन् इति। अन् इति एव ल्यूट् प्रत्ययस्य अन्ते आगच्छति, अतः अत्र ल्यूट् प्रत्ययः सम्यक् नास्ति। अन्ये पश्यन्तु, यत्, ण्यत्, ल्यप्। यत् प्रत्ययस्य प्रयोगः स्वरवर्णस्य अन्ते भवति, ण्यत् प्रत्ययस्य प्रयोगः हलन्तवर्णस्य अन्ते भवति। उपसर्ग यदि पूर्वे भवति तर्हि तत्र किं भवति? ल्यप् प्रत्ययस्य प्रयोगः भवति। अतः अत्र सम्यक् उत्तरं भवति ल्यप् प्रत्ययः इति। कथं भवति इत्युक्ते उपसर्ग पुनश्च गम धातु पुनश्च ल्यप् प्रत्ययः। अतः एतेषां योगदानेन एव उपगम्यः इति पदं सिद्धं भवति। अग्रे पश्यामः। श्रुतिः इत्यत्र प्रकृतिप्रत्ययः कः अस्ति? श्रुयुक्त सानच्, श्रुयुक्त शत्रु, श्रुयुक्त 3, श्रुयुक्त त। सम्यक् उत्तरं ये जानन्ति ते तु कमेण्ट् बाक्स् मध्ये वक्तुम् अर्हन्ति एव। श्रुतिः इति शब्दे सम्यक् उत्तरं किं भवति? प्रकृति पुनश्च प्रत्ययः कः भवति? अत्र सम्यक् उत्तरं भवति, सामान्यरूपेण पश्यन्तु, शत्रु दीर्घोकारान्त एव न भवति कुत्रापि, अतः एतद् अशुद्धं भवति। पुनश्च सानच् इति प्रत्ययस्य अन्ते आगच्छति आन अथवा मान, अतः एतदपि अशुद्धं भवति। त इति प्रत्ययस्य भवति, किन्तु त प्रत्ययस्य स्त्रीलिङ्गे किं भवति? आकार आगच्छति, अतः एतदपि न भवति। अतः सम्यक् अत्र भवति श्रुयुक्त 3 श्रुतिः इति सिद्धं भवति। अत्यन्तसरलाः प्रश्नाः सन्ति। अग्रिमं प्रश्नं प्रति गच्छामः। कर्तव्यः इत्यत्र प्रकृतिप्रत्ययः अस्ति। कर्तव्यः अत्र प्रकृतिप्रत्ययः किं भवति? कृयुक्त तव्यत्, कृयुक्त तव्य, करयुक्त त्रिच् पुनश्च कृयुक्त त्रिच्। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र पश्यन्तु, तव्य इति अन्ते अस्ति, अतः अत्र सम्यक् उत्तरं भविष्यति कृयुक्त तव्यत् इति। यतोहि तव्य इति प्रत्ययः नास्ति एव। तव्य इति अन्तिमवर्णः भवद्वयं भवति। तव्यत् इति मूलप्रत्ययः भवति। त्रिच् प्रत्ययः न भविष्यति, त्रिच् प्रत्ययः अपि न भविष्यति। कर् प्लस् त्रिच् तु न भवति, कृ प्लस् त्रुच् अपि नास्ति, यतोहि कर् इति धातुः एव नास्ति। अतः सम्यक् उत्तरम् अत्र भवति कृ प्लस् तव्यत्, प्रथमविकल्पः एव शुद्धं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। कृस् प्लस् त इत्यत्र कः पदम् अस्ति? कृस् धातु पुनश्च त प्रत्ययः, एतयोः मेलनेन शुद्धम् उत्तरं किं भवति?
कर्षतः, कष्टः, कृष्टः, कृषतः इति। सामान्यरूपेण पश्यन्तु अत्र सम्यक् उत्तरं किं भवन्ति, ये जानन्ति उत्तरं ते अपि कमेण्ट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। अत्र सम्यक् उत्तरं भवति कृष् प्लस् त कृष्टः इति शुद्धम् अत्र भवति। चिन्तयामि कदाचित् सन्धिसम्बन्धीय अपि वीडियो अपि आनयामः, तत्रापि इतोपि किञ्चित् अस्माकं ध्यानेन सह अपि तत्सर्वं पठनीयं, यतोहि सन्धिः अपि व्यञ्जनसन्धिः अपि कदाचित् अत्यन्तं महत्त्वपूर्णं भवति। अग्रे पश्यामः 19 प्रश्नः। तव तु प्रत्ययान्तपदम् अस्ति कृत, कृतवान्, कृति, कार्य। अत्यन्तं सरलः प्रश्नः एव अस्ति। अत्र सम्यक् उत्तरं भवति कृतवान् इति, यतोहि कृत इति पदे त प्रत्ययस्य प्रयोगः अभवत्, कृति इति पदे तीन् प्रत्ययस्य, पुनश्च कार्यः इति प्रत्यये अण्यत् प्रत्ययस्य प्रयोगः अभवत्। अत्र कार्य इति शब्दे अण्यत् प्रत्ययस्य प्रयोगः अभवत्। अतः सम्यक् उत्तरं भवति अत्र कृतवान् तवतु प्रत्यय एव। कृ प्लस् तवतु कृतवान् इति भवति। अनन्तरं तस्यापि तथैव परिवर्तनं त्रिषु लिङ्गेषु अपि भवति। अग्रिमप्रश्नः अस्ति, क्षणमेकं, शुष्कः अत्र कः प्रत्ययः अस्ति? घञ्, क, त, तृच्। सम्यक् उत्तरं भवन्तः अपि वक्तुम् अर्हन्ति। अत्र सम्यक् उत्तरं किं भवति? अत्र शुष्कः इति पदे अत्र प्रयोगः भवति तप्रत्ययस्य एव। तप्रत्ययस्य एव अत्र शुष्क इति पदे प्रयोगः भवति। क इति तु प्रत्ययः एव नास्ति, अतः एतत्तु अशुद्धं भवति। अतः सम्यक् उत्तरम् अत्र भवति शुष्कः तप्रत्ययः। अत्र किम् अस्ति? सूस् धातु, पश्यन्तु, सूस् धातु प्लस् त, सूस् प्लस् त शुष्कः इति सिद्धं भवति। अग्रे गच्छामः। मतु प्रत्ययान्तपदम् अस्ति। एतेषु कः मतु प्रत्ययान्तपदं वर्तते? मतु प्रत्ययान्तपदं किं भवति? तद्धितप्रत्ययः एव मतु प्रत्ययः एव भवति। अर्थात् तद्धितप्रत्ययस्य कश्चन अंशः भवति मतु प्रत्ययः। यथा कृदन्तप्रत्ययः आगच्छति, शत्रु, शानस्, तथैव मतु प्रत्ययः किं भवति? तद्धितप्रत्ययः। अत्र सम्यक् उत्तरं भवति श्रीमती इति। क्षणमेकम्, अत्र सम्यक् उत्तरं भवति श्रीमती इति। अत्र सम्यक् उत्तरमेव भवति, यतोहि पठिता इत्यत्र किं भवति? त प्रत्ययस्य प्रयोगः भवति। पुनश्च श्रोता अत्रापि तथैव त प्रत्ययस्य एव आगच्छति। मोदनम् अत्र ल्युट् प्रत्ययः आगच्छति। सम्यक् प्रत्यय उत्तरं भवति अत्र श्रीमती इति। अग्रिमप्रश्नः। त्यज् इति धातोः त्वा प्रत्ययान्त कथं भवति? त्यज् इति धातु स्थाने त्वा प्रत्ययं यदा योगः भवति तदा किं भवति? त्यागः, त्यक्त्वा, त्यक्तः, त्यजः। सम्यक् उत्तरं जानन्ति चेत् कमेण्ट् बाक्स् मध्ये लिखन्तु एव। त्यज इति धातुः त्वा प्रत्ययान्त भवति त्यक्त्वा इति। अत्र विसर्गस्य लोपः भवति, क्षम्यताम्, अत्र विसर्गः तु अत्र नास्ति एव, विसर्गभ्रमवशात् एव अत्र प्रयोगः अभवत्। त्यक्त्वा इति केवलमेव अत्र आगच्छति। त्यागः इत्यत्र किं भवति? त्यज् प्लस् घञ् प्रत्यय, एतयोः योगेन किं भवति? त्यागः इति भवति। अत्र घञ् प्रत्ययस्य प्रयोगः भवति। पुनश्च त्यक्तः अत्र त प्रत्ययस्य प्रयोगः भवति। अतः अत्र सम्यक् उत्तरं भवति त्यज पुनः त्वा त्यक्त्वा इति सिद्धं भवति। अग्रिमप्रश्नं प्रति गच्छामः। सुक्तिः इत्यत्र कः प्रत्ययः अस्ति? सुक्तिः इत्यत्र कः प्रत्ययः भवति? ति, तीन्, त्रिच्, त। सम्यक् उत्तरं ये जानन्ति ते अत्र वक्तुम् अर्हन्ति एव। अत्यन्तं सरलः प्रश्नः एव अस्ति। सुक्तिः इत्यत्र कः प्रत्ययः अस्ति? अत्र सम्यक् उत्तरं भवति तीन् प्रत्ययः। सु प्लस् तीन्, सु प्लस् अत्र उपसर्गः अपि अस्ति। सु प्लस् बच् युक्त तीन् सुक्तिः इति सिद्धं भवति। ति इति प्रत्ययः एव नास्ति, त्रि एव अन्तिमवर्णः भवति। प्रत्ययस्य अन्तिमवर्णः ति एव भवति। पुनश्च तृच् प्रत्ययः तु एव तत्रैव आगच्छति तद्धिते। पुनश्च त प्रत्यये स्त्रीलिङ्गे आगच्छति आकारः। अतः सम्यक् उत्तरं भवति सुक्ति इत्यत्र तीन् प्रत्ययस्य एव प्रयोगः भवति। सु प्लस् बच् युक्त तीन् सुक्तिः इति सिद्धं भवति। अग्रिमः अस्ति प्रश्नः। भव्यम् इत्यत्र प्रत्ययः भवति। भव्यम् इत्यत्र प्रत्ययः अस्ति। कः प्रत्ययः अस्ति? यत् प्रत्ययः, घञ् प्रत्ययः अथवा ण्यत् प्रत्ययः, ल्यप् प्रत्ययः। सम्यक् उत्तरं भवन्तः वक्तुम् अर्हन्ति। अत्र कः प्रत्ययः अत्र भवितुम् अर्हति? यत्, घञ्, ण्यत्, ल्यप्। ल्यप् प्रत्ययः न भविष्यति, यतोहि ल्यप् प्रत्ययः तत्र भवति यत्र उपसर्गः अस्ति, अत्र उपसर्गः नास्ति, अत्र ल्यप् प्रत्ययः नास्ति। पुनश्च ण्यत् प्रत्ययः कुत्र भवति?
ण्यत् प्रत्यय तत्र भवति यदि अन्ते व्यञ्जनवर्णः अस्ति तर्हि तत्र भवति ण्यत् प्रत्ययः। अत्र तु व्यञ्जनवर्णः नास्ति एव, अत्र धातुः भवति भू धातु, अन्ते आगच्छति हर्षोकार दीर्घोकार, क्षम्यतां, घञ् प्रत्ययान्तपदाः भवन्ति पुल्लिङ्गः सर्वदा, अत्र तु नपुंसकलिङ्गः अस्ति, अतः सम्यक् उत्तरम् अत्र भवति यत् इति। भू प्लस् यत्, अनन्तरं भू इत्यस्य उकारस्य किं भवति, गुणादेशः भवति, अनन्तरं किं भवति, भो इति भवति। अत्र भव्यम् इत्यत्र शुद्धम् उत्तरं भवति, अत्र प्रत्ययस्य प्रयोगः भवति, यत् प्रत्ययस्य एव अत्र प्रयोगः भवति। अग्रिमं प्रश्नं प्रति गच्छामः। पर्यावरणम् इत्यत्र कः प्रत्ययः अस्ति? अत्र रकारस्य तु नास्ति एव, अन्यर इति भवति, अन्यर हलन्त नास्ति एव। अस्तु, हाँ, पर्यावरणम् इत्यत्र कः प्रत्ययः? अन्यर्, ल्यूट्, सानच्, तबतु। अत्यन्तसरलः प्रश्नः एव अस्ति, जानन्ति चेत् उत्तरं वक्तुम् अर्हन्ति एव, अतः सम्यक् उत्तरं भवति। अत्र सम्यक् उत्तरं भवति ल्यूट् प्रत्ययः एव। पर्यावरणम् इत्यत्र ल्यूट् प्रत्ययः अस्ति, यतोहि अन्यर् प्रत्ययस्य अन्ते अन्य आगच्छति, अत्र महलन्तः अस्ति। पुनश्च अस्ति सानस् प्रत्ययस्य अन्ते आनः मानः आगच्छति, किन्तु अत्र महलन्तः अस्ति, अतः एतदपि न भवति, एतदपि न भवति। तबतु प्रत्ययस्य अन्ते तबत आगच्छति, अतः एतदपि न भवति, अतः सम्यक् उत्तरम् अत्र भवति ल्यूट् इति। किञ्चित् विभाजनं कुर्मः। परि पुनश्च आङ्, उपसर्गः अत्र भवति, आङ् इति उपसर्गः अस्ति, आ इति नास्ति, आङ् उपसर्गः, पुनश्च परि आ, पुनश्च अत्र धातुः अस्ति ब्रू, पुनश्च अग्रे अस्ति ल्यूट्। ल्यूट् इति प्रत्ययस्य अन्ते आगच्छति अन् इति, अतः सम्यक् उत्तरम् अत्र भवति पर्यावरणं। परियुक्त आङ्युक्त ब्रूयुक्त ल्यूट् पर्यावरणम्। अग्रिमः अस्ति विनयः इत्यत्र प्रकृतिप्रत्ययः कः अस्ति? बीजुक्त नीजुक्त यत्, बीजुक्त नयजुक्त घाण इति भवति, अत्र घाण प्रत्ययः नास्ति। बीजुक्त नीजुक्त घञ्, पुनश्च बीजुक्त नीजुक्त ल्यप्। सम्यक् उत्तरं किं भवन्तः अपि वक्तुम् अर्हन्ति कामेण्ट् बाक्स् मध्ये। अत्यन्तसरलः प्रश्नः अस्ति एव। हाँ, यत् प्रत्ययः तु तत्रैव भवति, स्वरान्ते अत्र अस्ति, किन्तु इतोपि उपसर्गः अत्र अस्ति, पुनश्च अतः अत्र भवितुं न अर्हति एव। घण् इति प्रत्ययः नास्ति, अत्र सम्यक् उत्तरं भवति बीजुक्त नीजुक्त घञ् विनयः इति भवति। ल्यप् प्रत्ययः तु बहु वदन्ति, किन्तु ल्यप् प्रत्ययः अत्र न भविष्यति, अत्र किं भवति, घञ् प्रत्ययः एव भवति। बीजुक्त न प्लस् घञ् अव्ययपदे प्रयोगं भवन्ति, तेषाम् अन्ते अपि विसर्ग इत्यादि अपि न आगच्छति। एतद् किमस्ति, पुल्लिङ्गान्तशब्दः अस्ति, अतः अत्र सम्यक् उत्तरं भवति बीजुक्त नीजुक्त घञ् विनयः इति। अग्रिमं प्रश्नं प्रति गच्छामः। आकृतिः अत्र प्रकृतिप्रत्ययः कः अस्ति? आकृतिमध्ये प्रकृतिप्रत्ययः किं भवति? वक्तुम् अर्हन्ति एव। आक् प्लस् क्रूजुक्त ति तु न भवति, यतोहि ति इति प्रत्ययः नास्ति। आङ् प्लस् क्रूजुक्त त्रि, आङ् प्लस् क्रूजुक्त ति, ति इति प्रत्ययः एव नास्ति। पुनश्च आङ् अत्र भ्रमवशात् एवम् अभवत्, हर्षोकार अभवत्, किन्तु आ इति भवति। आङ् प्लस् क्रूजुक्त तीन्, एतत् सम्यक् भवति। आ प्लस् क्रूजुक्त त्रिच्, एतत् न भवति, अतः आकृतिमध्ये किं भवति, तीन् प्रत्ययस्य प्रयोगः भवति। आङ् उपसर्गः, कृ धातु, अनन्तरम् अस्ति तीन् प्रत्ययः, अतः एवं प्रकारेण आकृति इति पदं सिद्धं भवति। पुनश्च तीन् प्रत्ययान्तशब्दाः अपि न स्त्रीलिङ्गान्तः भवन्ति, अतः अत्र आकृतिः अपि स्त्रीलिङ्गशब्दः अस्ति। उपसर्ग इत्यत्र कः प्रत्ययः अस्ति? कश्चन पदः अस्ति उपसर्गः इति, उपसर्गशब्दे कः प्रत्ययः भवति? यत् प्रत्ययः, ण्यत् प्रत्ययः, घञ् प्रत्ययः, ता प्रत्ययः। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। उपसर्ग इत्यत्र कः प्रत्ययः अस्ति? उपसर्ग इत्यत्र कः प्रत्ययः अस्ति? यत्, ण्यत्, घञ्, ता। अत्र सम्यक् उत्तरं भवति उपसर्ग इत्यत्र घञ् प्रत्ययः एव भवति। उपसर्ग इत्यत्र घञ् प्रत्ययः एव अत्र सिद्धं भवति। यथा पश्यन्तु, उप प्लस् सृज् प्लस् घञ् उपसर्ग इति एतत् सिद्धं भवति, ता प्रत्ययः तु न भवति एव। अग्रिमप्रश्नः अस्ति, उपयोगः इत्यत्र कः प्रत्ययः अस्ति? घञ् प्रत्ययः अथवा यत् प्रत्ययः अथवा ण्यत् प्रत्ययः अथवा अन्यर् प्रत्ययः। अन्यर् प्रत्ययः तु न भविष्यति, यतोहि अन्यर् प्रत्ययस्य अन्ते अन्य इति आगच्छति, अतः अन्यर् प्रत्ययः तु न भवति एव। अग्रे अस्ति ण्यत्, यत्,
ण्यत् यत् अपि न भवति, यतोहि ण्यत् यत् इति प्रत्ययोः अन्ते य आगच्छति, अत्र य अपि नास्ति, अतः सम्यक् उत्तरम् अत्र भवति घाय् प्रत्ययः इति। कथं भवति? उप जुक्त यूज्, उप प्लस् यूज् अनन्तरम् अस्ति घाय्, उप प्लस् यूज् प्लस् घाय्, एतत् सिद्धं भवति, अतः सम्यक् उत्तरम् अत्र भवति उपयोगः, घाय् प्रत्ययस्य प्रयोगः भवति। अन्तिमप्रश्नः अस्ति चजो कुशिन्यतो अस्य उदाहरणं किम्? एकं सूत्रमस्ति चजो कुशिन्यतो अस्य उदाहरणं किं भवति? चत्वारविकल्पाः सन्ति। मूर्ज्यः, वक्तः, मार्गः, मार्ग्यं पुनश्च वक्तुम्। अत्र सम्यक् उत्तरं भवति अन्तिमम् एव, क्षम्यतां तृतीयवर्णे मार्ग्यम् इति अत्र शुद्धं भवति। एवं केचन अद्यतनप्रश्नाः आसन्, येषां विषये वयम् अत्र सामान्यरूपेण चर्चां कृतवन्तः, सामान्यरूपेण प्रकृतिप्रत्ययसन्दर्भम् अपि ज्ञातवन्तः। वयं पुनः मिलामः अग्रिमसत्रे, तत्र इतोपि वयं व्याकरणसन्दर्भे अपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।